अयम् मे वरणो मणिसरवत्मक्षरणो वृषाः तेनारभस्वत्वम् शत्रून् प्रवृणीयितुरस्य वः प्रैणाञ्छिणीः प्रवृणारभस्वमणिस्ते अस्तु पुररेता पुरस्तात् अवाहयन्तवरणेन देवाभ्याचारवसूराणाम् स्वश्वाः अयम् मणिर्वारणो विश्वभेषजसहस्राक्षो हरितो हिरण्यराः स ते शत्रूनधरान् वादयाति पूर्वस्तान्नभ्रुहिये त्वा द्विषन्ति अयम् ते कृत्याम् वितताम् पौरुषेयादयम् भयात् अयम् त्वा सर्वस्मात् पापाद्वरणो वारयिष्यते वरणो वारयाता अयम् देवो वनस्पतिः यक्ष्मो यो अस्मिन्नाविष्टस्तमो देवा अवीवरन् स्वप्नम् सुप्ता यदि पश्यासि पापम् मृगस्मृतिम् यदि गावादजुष्टाम् परीक्षवाच्छगुने पापवादादयम् मणिर्वारणो वारयिष्यते अरात्यास्त्वा निर्गत्याभिचारादथो भयात् मृत्योरोजीयसो वधाद्वरणो वारयिष्यते किन्मे माता जन्मे पिता भ्रातरो यच्च मे स्वायदेनश्च कृमामयम् ततो नो वारयिष्यते यम् देवो वनस्पतिः वरणेन प्रव्यथिता भ्रातर्व्यापे सबन्धवः असोर्तम् रजोऽव्यगुस्तेयम् यधमन्तवाः अरिष्टोऽहमरिष्टगुराजुष्मान् सर्वपूरुषः तम् मायम् वरणो मणिः परिपातु दिशो दिशः अयम् मे वर्णमुरशिराजाः देवो वनस्पतिः स मे शत्रोन्निपादतामिन्द्रो दस्योः निवासूरान् इमम् बिभर्मिवर्णमायुष्मान् शतशारदः समे राष्ट्रम् च क्षत्रम् च पशूरोजश्च मे दधत् यथा वातो वनस्पतीन् वृक्षान् भनक्त्योजसा एवासपत्नान् मे भङ्गि पूर्वान् जाता उतापरान् वरणस्त्वाभिरक्षतो यथा वातश्चाग्निश्च वृक्षान् सातो वनस्पतीन् एवासपत्नान् मेप्साहि पूर्वान् जाता उतापरान् वरणस्त्वाभिरक्षतो यथा वातेन प्रक्षीणा वृक्षाशेर्यर्पिताः एवासपत्नांस्त्वम् मम विप्रक्षीणीन्यर्पय पूर्वान् जातान् उतापरान् वरणस्त्वाभिरक्षतो ताम् त्वम् प्रच्छिन्धि वर्णपुरादिष्टात् पुरायोषः ययेनम् वशुषुदिप्सम् दियेजाश्च राष्ट्रदिप्सवाः यथा सूर्यो अतिभाति यथास्मिन् तेजाहीतम् एवामे वरणो मणिः कीर्तिम् भूतिर्निगच्छतु तेजसा मासमुक्षतु यशसा समानक्तुमा यथा यशश्चन्द्रमस्यादित्ये च न चक्षसि एवामे वरणो मणिः कीर्तिम् भूतिर्निगच्छतु तेजसा मासमुक्षतु यशसा समानक्तुमा यथा यशः पृथिव्याम् यथास्मिन् जातवेदसि एवामे वरणो मणिः कीर्तिम् भूतिर्निगच्छतु तेजसा मासमुक्षतु यशसा समानक्तुमा यथा यशः कन्यायाम् यथास्मिन् संभृते रथे एवामे वरणो मणिः कीर्तिम् भूतिर्निगच्छतु तेजसा मासमुक्षतु यशसा समानक्तुमा यथा यशः सोमपीते मधुपर्के यथा यशाः एवामे वरणो मणिः कीर्तिम् भूतिर्निगच्छतु तेजसा मासमुक्षतु यशसा समानक्तुमा यथा यशोऽग्निहोत्रे वर्षकाले यथा यशाः एवामे वरणो मणिः कीर्तिम् भूतिर्निगच्छतु तेजसा मासमुक्षतु यशसा समानक्तुमा यथा यशो यजमाने यथास्मिन् यज्ञाहीतम् एवामे वरणो मणिः कीर्तिम् भूतिर्निगच्छतु तेजसा मासमुक्षतु यशसा समानक्तुमा यथा यः प्रजापतो यथास्मिन् परमेष्टिः
एवामेव रणो मणिकीर्तिम् भूतिर्नियच्छतु तेजसा मासमुक्षतु यशसा समानक्तुमा यथा देवेष्वमृतम् यथैषु सत्यमाहीतम् एवामेव रणो मणिकीर्तिम् भूतिर्नियच्छतु तेजसा मासमुक्षतु यशसा समानक्तुमा इन्द्रस्य प्रथमो रथो देवानामपरो रथो वरुणस्य तृतीयरित अहीनामपरमारथस्थाणुमाहारथारिषत् गर्भशोचिस्तरुणकमश्वस्य वारपुरुषस्य वाराः रथस्य बन्धूरम् अवश्वेतपदाय हि पूर्वेण चापारेण च उदप्लुतमेव दार्वहीनामरसम् विषम् वारुग्णम् अरङ्कुशो निमज्जोन्मज्ज पुनरब्रवीत् उदप्लुतमेव दार्वहीनामरसम् विषम् वारुग्णम् वैद्वोऽन्तिकसर्नीलम् वैद्वश्मित्रमुतासितम् वैद्वोरथर्याशिरः संविभेदप्रदाक्वाः वैद्वप्रेहि प्रथमो नुत्वा वयमेवसि अहेयम्यस्य तात्पथो येन स्मा वयमेवसि इदम् वैद्वो आचार्यते तमस्य परायणम् इमान्यर्वतः पदाहिज्ञो वाजिनीवतः संयतम् न विष्पारद्यात्तम् न संयमत अस्मिन् क्षेत्रे द्वावहि स्त्री च पुमांश्च तावभावरसा अरसा स इहाः जोलेयम् तीरे दूरये घनेन हन्निवृष्टिकर्मयम् दण्डेनागतम् अथाश्वस्तेदम् भेषजमुभयोः स्वजस्य च इन्द्रो मेहि पघायन्त महिम् वैद्वो आरन्धयत् वैद्वस्य मन्महे वयम् स्थिरस्य स्थिरधाम्नः इमे पश्चावृताः कवः प्रतीध्यतासते नष्टा सर्वो नष्टवेषा हता इन्द्रेण वज्रिणा जघानेन्द्रो जग्निमा वयम् हतास्तिरश्चिराजनो निपिष्टा सप्रदाः कवः दर्भिम् करिकृतम् चित्रम् दर्भेष्वासितम् जहि कैरातिका कुमारिका सखाकर्णजिभेषजम् हिरण्यजीभिरभ्रेभिर्गिरेणामुपयसानोषो आयमागम्यवाभिषक्वृष्णिहापराजितः सवे स्वजस्य जम्भरमुभयोर्वृष्टिकस्य च इन्द्रो मेहि वरन्धयन् मित्रश्च वरुणश्च वातापर्जन्यो इन्द्रो मेहि वरन्धयप्रदाः कुञ्चप्रदाक्वम् स्वयम् तिरश्चिराजम् कसन्नीलम् दशोरथिम् इन्द्रो जघानप्रथमम् जलितारमहेतव तेषामुदृह्यमाणानाम् कस्मित्तेषामसद्दसाः संहितेषान्यग्रभम् पौञ्जष्टजीव सर्वाणम् सिंहोर्मध्यम् परेत्यव्यनिजमहेर्विषम् अहीनाम् सर्वेषाम् विषम् पराः वहन्तु सिन्धवः हतास्तिरश्चिराजो निपिष्टाः प्रदाः कवः ओषधीनामहम् वृण उर्वरीरिव साधुया नयाम्यर्वदीरिवाहे निनयितो ते विषम् यदग्नौ सूर्ये विषम् पृथिव्यामोषधीषु यत् कान्दाविषम् कनग्नकम् ध्येत्वैतो ते विषम् एनग्निजावोषधीनाम् येऽप्सजा विद्युत आवभूवुः येषाम् जातानि बहुधा मान्दितेभ्यः सर्वेभ्यो नमसा विधेम तौ दीनामासि कन्याः धृतादीनामवासि अधस्पदेन ते पदागते विषयदोषणम् अङ्गादङ्गात्वच्यावयम् परिवर्जय अधा विषस्य जगतेजो वाजीनम् तदेतुते आरे अर्भोद्विषमारोद्विषे विषमप्रागपि अग्निर्विषमहे निरधान् सोमो निरणीन् दंष्टारमन्वर्गाद्विषमहीरमृता इन्द्रस्य उजस्थेन्द्रस्य सहस्तेन्द्रस्य परम् स्थेन्द्रस्य वीर्या आंस्थेन्द्रस्य निम्नम् स्था जिष्णवे योगाय ब्रह्मयोगैर्वो विरग्नि
इन्द्रस्यौजस्थेन्द्रस्य सहस्थेन्द्रस्य परंस्थेन्द्रस्य वीर्यास्थेन्द्रस्य निम्नम् स्था जिष्णवे योगाय क्षत्रयोगैर्वो युनज्मि इन्द्रस्यौजस्थेन्द्रस्य सहस्थेन्द्रस्य परंस्थेन्द्रस्य वीर्यास्थेन्द्रस्य निम्नम् स्था जिष्णवे योगायेन्द्रयोगैर्वो युनज्मि इन्द्रस्यौजस्थेन्द्रस्य सहस्थेन्द्रस्य बलंस्थेन्द्रस्य वीर्यास्थेन्द्रस्य निम्नम् स्था जिष्णवे योगाय भौमयोगैर्वो युनज्मि इन्द्रस्यौजस्थेन्द्रस्य सहस्थेन्द्रस्य बलंस्थेन्द्रस्य वीर्यास्थेन्द्रस्य निम्नम् स्था जिष्णवे योगायाक्षुयोगैर्वो युनज्मि इन्द्रस्यौजस्थेन्द्रस्य सहस्थेन्द्रस्य बलंस्थेन्द्रस्य वीर्यास्थेन्द्रस्य निम्नम् स्था जिष्णवे योगाय विश्वानिमा भूतान्युपतिष्ठन्तु युक्ताम आपस्था अग्नेर्भागस्था अपाम् शुक्रमापो देवीर्वर्चोः अस्मासु धत्ता प्रजापतेर्बोधाम्नास्मै लोकाय साधये इन्द्रस्य भागस्था अपाम् शुक्रमापो देवीर्वर्चोः अस्मासु धत्ता प्रजापतेर्बोधाम्नास्मै लोकाय साधये सोमस्य भागस्था अपाम् शुक्रमापो देवीर्वर्चोः अस्मासु धत्ता प्रजापतेर्बोधाम्नास्मै लोकाय साधये वरुणस्य भागस्था अपाम् शुक्रमापो देवीर्वर्चोः अस्मासु धत्ता प्रजापतेर्बोधाम्नास्मै लोकाय साधये मित्रावरुणयोर्भागस्था अपाम् शुक्रमापो देवीर्वर्चोः अस्मासु धत्ता प्रजापतेर्बोधाम्नास्मै लोकाय साधये यमस्य भागस्था अपाम् शुक्रमापो देवीर्वर्चोः अस्मासु धत्ता प्रजापतेर्बोधाम्नास्मै लोकाय साधये पितॄणाम् भागस्था अपाम् शुक्रमापो देवीर्वर्चोः अस्मासु धत्ता प्रजापतेर्बोधाम्नास्मै लोकाय साधये देवस्य सवितुर्भागस्था अपाम् शुक्रमापो देवीर्वर्चोः अस्मासु धत्ता प्रजापतेर्बोधाम्नास्मै लोकाय साधये यो व आपोपाम् भागो ओप्स्वा आन्तर्यजुष्यो देवयजनः इदम् तमयजावितमाभ्यवरिक्षि तेन तमभ्यजावो योऽस्मान् वेष्टिजम् वयम् विष्मः तम् मधेयम् तम् स्त्रीहीयानेन ब्राह्मणानेन कर्मणानयावेन्याम् यो यावोपामूर्मिणत्वा आन्तर्यजुष्यो देवयजनः इदम् तमधिजावितमाभ्यवरिक्षि तेन तमभ्यजावो योऽस्मान् वेष्टिजम् वयम् विष्मः तम् वधेयम् तम् स्त्रीहीयानेन ब्रह्मणानेन कर्मणानयावेन्या यो व आपोपाम् वत्सोऽप्स्वा आन्तर्यजुष्यो देवयजनः इदम् तमधिजावितम् माभ्यवनिक्षि तेन तमभ्यजावो योऽस्मान् वेष्टिजम् वयम् विष्मः तम् वधेयम् तम् स्त्रीहीयानेन ब्रह्मणानेन कर्मणानयावेन्या यो व आपोपाम् वृषभोऽप्स्वा आन्तर्यजुष्यो देवयजनः इदम् तमधिजावितम् माभ्यवनिक्षि तेन तमभ्यजावो योऽस्मान् वेष्टिजम् वयम् विष्मः तम् वधेयम् तम् स्त्रीहीयानेन ब्राह्मणानेन कर्मणानयावेन्या यो व आपोपाम् हिरण्यगर्भोऽप्स्वा आन्तर्यजुष्यो देवयजनः इदम् तमधिजावितम् माभ्यवनिक्षि तेन तमभ्यजावो योऽस्मान् वेष्टिजम् वयम् विष्मः
तम् वधेयम् तम् स्त्रीः यानेन ब्रह्मणानेन कर्मणानयामेन्या यो वामश्वामश्वामृष्ण्यदिव्योऽप्स्वा आन्तर्यजुष्यो देव यजनः इदम् तमतिसृजामि तम्माभ्यवनिक्षे तेन तमभ्यसृजामो योऽस्मान् वेष्टियम् वयम् विश्वः तम् वधेयम् तम् स्त्रीः यानेन ब्रह्मणानेन कर्मणानयामेन्या येन आवो वामग्नजोऽप्स्वा आन्तर्यजुष्याः देव यजनाः इदम् तानतिसृजामि तान्नाभ्यवनिक्षे तैस्तमभ्यसृजामो योऽस्मान् वेष्टियम् वयम् विश्वः तम् वधेयम् तम् स्त्रीः यानेन ब्रह्मणानेन कर्मणानयामेन्या यदर्वाचीनम् त्रैराजनादरेतम् किञ्चोदिमा आपो मातस्मात् सर्वस्माद्वरितात् पान्तम् भरतः समुद्रम् अप्रहीणो विश्वायो निपपीतन अरिष्टाः सर्वभायसो माच नः किञ्चनामवत् अरिप्रापो अपरिप्रभस्मत् प्रास्मदेनोदुरितम् सुप्रतीताः प्रविश्वप्न्यम् प्रवरम् वहन्तो विष्णाः कमोदितपत्रः पृथिवी संसितोऽग्नितेजाः पृथिवीवरविक्रमेहम् पृथिव्यास्तम् निर्भजामो योऽस्मान् वेष्टियम् वयम् विश्वः समाजीवीत्रम् प्राणो जहातो विष्णोः कमोदरपत्नःन्तरिक्षसंसितो वायुतेजाः अन्तरिक्षमनुविक्रमेहमन्तरिक्षात्तम् निर्भजामो योऽस्मान् वेष्टियम् वयम् विश्वः समाजीवीत्रम् प्राणो जहातो विष्णोः कमोदरपत्नःद्यौसंसितः सूर्यतेजाः दिवमनुविक्रमेहम् दिवस्तम् निर्भजामो योऽस्मान् वेष्टियम् वयम् विश्वः समाजीवीत्रम् प्राणो जहातो विष्णोः क्रमोदरपत्नः दिक्षंसितो मनस्तेजाः दिशो नुविक्रमेहम् दिग्भस्तम् निर्भजामो योऽस्मान् वेष्टियम् वयम् विश्वः समाजीवीत्रम् प्राणो जहातो विष्णोः कमोदरपत्नः संसितो वाततेजाः आशानुविक्रमेहमाशाभ्यस्तम् निर्भजामो योऽस्मान् वेष्टियम् वयम् विश्वः समाजीवीत्रम् प्राणो जहातो विष्णोः कमोदरपत्नः संसितः सामतेजाः ऋचोनुविक्रमेहमृभ्यस्तम् निर्भजामो योऽस्मान् वेष्टियम् वयम् विश्वः समाजीवीत्रम् प्राणो जहातो विष्णोः क्रमोदरपत्नः यज्ञसंसितो ब्रह्मतेजाः यज्ञमनुविक्रमेहम् यज्ञात्तम् निर्भजामो योऽस्मान् वेष्टियम् वयम् विश्वः समाजीवीत्रम् प्राणो जहातो विष्णोः क्रमोदरपत्नः औषधीः संसितः सोमतेजाः ओषधीरनुविक्रमेहमोषधीभ्यस्तम् निर्भजामो योऽस्मान् वेष्टियम् वयम् विश्वः समाजीवीत्रम् प्राणो जहातो विष्णोः क्रमोदरपत्नः संसितो वरुणतेजाः अपोनुविक्रमेहमभ्यस्तम् निर्भजामो योऽस्मान् वेष्टियम् वयम् विश्वः समाजीवीत्रम् प्राणो जहातो विष्णोः क्रमोदरपत्नः संसितोन्नतेजाः कृषिमनुविक्रमेहम् कृष्यास्तम् निर्भजामो योऽस्मान् वेष्टियम् वयम् विश्वः समाजीवीत्रम् प्राणो जहातो विष्णोः क्रमोदरपत्नः प्राणसंसितः पुरुषतेजाः प्राणमनुविक्रमेहम् प्राणात्तम् निर्भजामो योऽस्मान् वेष्टियम् वयम् विश्वः समाजीवीत्रम् प्राणो जहातो इदमस्माकमुद्भिन्नमस्माकमभ्यष्टाम् विश्वाः पृतनारायेः इदमहमामुष्यायणस्यामुष्याः पुत्रस्य वर्चस्तेजः प्राणवायुम्
पादयामीदमेन मधराञ्चम् पादयामि सूर्यस्यावृतमम्बावर्ते दक्षिणामम्बावृतम् सा मे द्रवीणै यच्छतु सा मे ब्राह्मणवर्चसम् दिशो ज्योतिष्मदीरभ्यावर्ते ता मे द्रवीणै यच्छन्तु ता मे ब्राह्मणवर्चसम् सप्तर्षीरभ्यावर्ते ते मे द्रवीणै यच्छन्तु ते मे ब्राह्मणवर्चसम् ब्रह्माभ्यावर्ते तन्मे द्रवीणै यच्छन्तु तन्मे ब्राह्मणवर्चसम् ब्राह्मणा अभ्यावर्ते ते मे द्रवीणै यच्छन्तु ते मे ब्राह्मणवर्चसम् यम् वयम् मृगजामहे तम् वदैस्त्रेणवामहे व्यात्ते वरमेष्टिनो ब्रह्मणाभिः पदामताम् वैश्वानरस्य जन्मश्राभ्याम् येतिस्तम् समादादभिः इयन्तम् स्वात्माहूतिः समिद्देवी सहीयसी राज्ञो वरुणस्य बन्धोहि सोमामुष्याय नमोष्याः पुत्रमन्ने प्राणे वधान यत्ते अन्नम् भुवस्पदाक्षीयति पृथिवीमनो तस्य नस्तम् भुवस्पते संरक्ष प्रजापते अपो दिव्याचायषम् रसेन समवृक्ष्महि पयस्वानग्नागमम् तम् मासम् सृजवर्जसा सम्माग्ने वर्चसा सृजसम् प्रजया समायुषा विद्यम् मे अस्य देवा इन्द्रो विद्यात् सहर्षिभिः यदग्ने अद्य मिथुनाशपातो यद्वाचस्पृष्टम् जनयन्त देवाः मन्योर्मनसः शरव्याजायते जानना विद्यहृदयेनातुधानान् पराश्रिणीः तपसा यातुधानान् पराग्ने रक्षो हरसाश्रिणीः परार्चिषा भूरदेवांश्रिणीः पराः सुतृपशोषु चतुश्रिणीः अपामस्मै वज्रम् प्रहरामि चतुर्भृष्टिम् शेर्णभिद्याय विद्वान् सो अस्याङ्गानि प्रश्रेणातु सर्वातम् मे देवानुजानन्तु विश्वे अराजीयोर्धातर्यस्य दुर्भाग्यो दिशतश्विनः अपि पृष्ठाम्योजयसा वर्ममयम् मणिष्ठाराम् जातः करिष्यति पूर्णो मन्थेन मागवत्रसेन यत्वा शिक्वः परावधेत्तक्षाहस्तेन स्याः आपस्त्वा तस्मात् जीवलाः पुनन्तु शुचयः शुचिम् हिरण्यस्वगणम् मणिश्रद्धाम् यज्ञम् महोदधत् गृहे वसतुनोतीथिः तस्मै घृतम् सुराम् मध्वन्नमन्नम् क्षदामहे सरप्युदेव पुत्रेभ्यः श्रेयश्रेयश्चिकित्सतु भूयो भूयश्वश्वो देवेभ्यो मणिरेत्य यमवर्धात् बृहस्पतिर्मणिम् भारम् घृतश्च्युतमुग्रम् खादिरमोजसे तमग्निः प्रत्यमुञ्चततो अस्मै दुहाज्यम् भूयो भूयश्वस्वस्ते रक्तम् दीढतो जहि यमवर्धात् बृहस्पतिर्मणिम् भालम् घृतश्च्युतमुग्रम् खादिरमोजसे तमिन्द्रः प्रत्यमुञ्चतौ जसे वीर्याजकम् सोऽस्मै बलमिन्दुहे भूयो भूयश्वस्वस्ते रक्तम् दीढतो जहि यमवर्धात् बृहस्पतिर्मणिम् भालम् घृतश्च्युतमुग्रम् खादिरमोजसे तम् सोमः प्रत्यमुञ्चत महेश्वोत्राय चक्षसे सोऽस्मै वर्चयिद्दुहे भूयो भूयश्वस्वस्ते रक्तम् दीढतो जहि यमवर्धात् बृहस्पतिर्मणिम् भालम् घृतश्च्युतमुग्रम् खादिरमोजसे तम् सूर्यः प्रत्यमुञ्चतरेमाजगद्दिशाः सोऽस्मै भूतिमिद्दुहे भूयो भूयश्वस्वस्ते रक्तम् दीढतो जहि यमवर्धात् बृहस्पतिर्मणिम् भालम् घृतश्च्युतमुग्रम् खादिरमोजसे तम् बिभ्रच्छन्दमाः मणिमधूराणाम् पुरोजयप्राणवानाम् हिरण्यनीः सोऽस्मै श्रियमिद्दुहे भूयो भूयश्वस्वस्ते रक्तम् दीढतो जहि
यमवद्रात् बृहस्पतिर्वाताय मणिमाशवे सोऽस्मै वाजिनम् दुहे भूयो भूयश्वस्वस्ते रक्तम् दीक्षतो जहि यमवद्रात् बृहस्पतिर्वाताय मणिमाशवे ते देवाम् मणिनाः कृषिमश्विनाः अभिरक्षतः सभिषग्भ्याम् महोदुहे भूयो भूयश्वस्वस्ते रक्तम् दीक्षतो जहि यमवद्रात् बृहस्पतिर्वाताय मणिमाशवे तम्यभ्रत्सहिता मणिम् ते देदमादयस्वाहा सोऽस्मै सूनताम् दुहे भूयो भूयश्वस्ते रक्तम् दीक्षतो जहि यमवद्रात् बृहस्पतिर्वाताय मणिमाशवे तमापो बिभ्रतीर् मणिम् सदा पञ्चक्षीताः साभ्योऽमृतविद्रुहे भूयो भूयश्वस्ते रक्तम् दीक्षतो जहि यमवद्रात् बृहस्पतिर्वाताय मणिमाशवे तम् राजा वरुणो मणिम् प्रत्यमुञ्चत शम्भुवम् सोऽस्मै सत्यमिद्रुहे भूयो भूयश्वस्ते रक्तम् दीक्षतो जहि यमवद्रात् बृहस्पतिर्वाताय मणिमाशवे तम् देवा बिभ्रतो मणिम् सर्वान् लोकान् युधाजयन् सरेभ्यो जिनिविन्दुहे भूयो भूयश्वस्ते रक्तम् दीक्षतो जहि यमवद्रात् बृहस्पतिर्वाताय मणिमाशवे तमिमम् देवताः मणिम् प्रत्यमुञ्चन्त शम्भुवम् साभ्यो विश्वविद्रुहे भूयो भूयश्वस्ते रक्तम् दीक्षतो जहि ऋतवस्तमभद्रतास्तमास्तमभद्रता संवत्सरस्तम् बद्ध्वा सर्वम् भूतम् विरक्षति अन्तर्देशाभद्रत प्रतिशस्तमभद्रता प्रजापतिसृष्टो मणिर्दीक्षतो मेधराम् अगः अथर्वाणो भद्रता सर्वणाभद्रता तैर्मेदिनो अङ्गीरसो दस्यो नाम्यभिरस्फुरस्ते रक्तम् दीक्षतो जहि तम् धाता प्रत्यमुञ्चदशभूतम् कल्पयत् ते रक्तम् दीक्षतो जहि यमवद्रात् बृहस्पतिर्देवेभ्यो असुरक्षितिम् समायम् मणिराजभद्रसेन भवत्यथा यमवद्रात् बृहस्पतिर्देवेभ्यो असुरक्षितिम् समाजम् मणिराजवत्सह गोभीरभिरन्नेन प्रजया सह यमवद्रात् बृहस्पतिर्देवेभ्यो असुरक्षितिम् समाजम् मणिराजवत्सहम् वीजमाभ्याम् महसा भूत्याः सह यमवद्रात् बृहस्पतिर्देवेभ्यो असुरक्षितिम् समाजम् मणिरागमन्मथोद्धृतस्य धारया कीलालेन मणिः सह यमवद्रात् बृहस्पतिर्देवेभ्यो असुरक्षितिम् समायम् मणिरागमदूर्जयापजसा सहस्रवीणेन श्रिया सह यमवद्रात् बृहस्पतिर्देवेभ्यो असुरक्षितिम् समायम् मणिरागमत्तेजसात्मिष्याः सह यशसा कीर्त्याः सह यमवद्रात् बृहस्पतिर्देवेभ्यो असुरक्षितिम् समाजम् मणिरागमत्सर्वाभिर्भूतिभिः सह तमिमम् देवताः मणिम् मह्यम् ददतु पुष्टये अभिपुङ्क्षत्रवर्धनम् सपत्रलम्भनम् मणिम् ब्रह्मणा तेजसा सह प्रतिमुञ्चामि मे शिवम् असपत्रः सपत्नः सपत्रान्मेधरामकः उत्तरम् विषयतो मामयम् मणिष्ठेनोतु देवयाः यस्य लोकानिमेत्रयः पयोः दुग्धमुपासते समायमधीरोहतु मणिश्रैष्ठ्यायमोद्धतः यम् देवाः पितरोः मनुष्या उपजीवन्ति सर्वदा समायमधीरोहतु मणिश्रैष्ठ्यायमोद्धतः यथा वीरमुर्वरायाम् कृष्णे बालेन रोहति एवामयि प्रजा पशवोन्नमन्नम् विरोहतो यस्मै त्वा यज्ञवर्धनमणेः प्रत्यवोचम् शिवम् तन्नो दक्षिणमणे श्रेष्ठ्याय जिम्मतात् एतमिद्वम् समाहीतम् जुषाणो अग्ने प्रतिहर्यहोमैः तस्मिन् विदेम सुमतिम् स्वस्ति प्रजाम् चक्षुः पशून् समिद्धे जातवेदति ब्रह्मणा
कस्मिन्नङ्गे तपो अस्याधितिष्ठति कस्मिन्नङ्गे ऋतवस्याहीतम् क्व व्रतम् क्व श्रद्धास्य तिष्ठति कस्मिन्नङ्गे सत्यमस्य प्रतिष्ठितम् कस्मादङ्गात् दीप्यते अग्निरस्य कस्मादङ्गात्पवते मातरिष्वाः कस्मादङ्गात् दिवीमेतेधि चन्द्रमाः महस्कम्भस्य विमानो अङ्गम् कस्मिन्नङ्गे तिष्ठति भूमिरस्य कस्मिन्नङ्गे तिष्ठत्यन्तरिक्षम् कस्मिन्नङ्गे तिष्ठत्याहिताद्यौः कस्मिन्नङ्गे तिष्ठत्युत्तरम् दिवः वा प्रेप्सम् दीप्यत ऊर्ध्वो अग्निह्वा प्रेप्सम् भवते मातरिष्वाः यत्र प्रेप्सम् तेरभिदम् चावृतस्कम्भन्तम् ब्रूहिगतमस्मि देवतः क्वार्धमासाः परयम् निमादाः संवत्सरेण सहदम् विधानाः यत्र यन्त्रतमो यत्रार्तराः स्कम्भन्तम् ब्रूहिगतमस्मि देवतः क्वा प्रेप्सम् तीव्रति विरूपे अहोरात्रेऽवतः संविधाने यत्र प्रेप्सम् तीरभियन्त्रापस्तम्भन्तम् ब्रूहिगतमस्मि देवतः यस्मिन् स्तब्धा प्रजापतिर्लोकान् सर्वान् अधारयत् सम्भन्तम् ब्रूहिगतमस्मि देवतः यत्परमावमम् यच्च मध्यमम् प्रजापतिः सदे विश्वरूपम् कियदास्कम्भप्रविवेशभूतावेशत्यभूव कियदास्कम्भप्रविवेशभूतम् कियद्भविष्यतम् वासरे स्यात् एकम् यजङ्गमग्रेणोत्सहस्रधा कियदास्कम्भप्रविवेश तत्र यत्र लोकांश्चैकोशांश्चापो ब्रह्मजनाः विदुः असच्च यत्र सच्चान्तस्कम्भन्तम् ब्रूहिगतमस्मि देवतः यत्र तपः पराक्रम्य व्रतम् धारयत्युत्तरम् व्रतम् च यत्र श्रद्धाचावो ब्रह्म समाहितास्कम्भन्तम् ब्रूहिगतमस्मि देवतः यस्मिन् भूमिरन्तरिक्षम् यस्मिन्नध्याहिता यत्राग्निश्चन्द्रमाः सूर्यो वातम् तिष्ठम् जात्पीतास्कम्भन्तम् ब्रूहिगतमस्मि देवतः यस्य त्रयस्त्रिंशद्देवा अङ्गे सर्वे समाहिताः सम्भन्तम् ब्रूहिगतमस्मि देवतः यत्र यः प्रथमजायतः सामयजुर्महि एकर्षिर्यस्मिन्नार्पीतस्कम्भन्तम् ब्रूहिगतमस्मि देवतः यत्रामृतम् च मृत्युश्च पुरुषेधि समाहीते समुद्रो यस्य नाड्याः पुरुषेधि समाहीतास्कम्भन्तम् ब्रूहिगतमस्मि देवतः यस्य ततस्रः प्रतिशो नाड्याः तिष्ठन्ति प्रव्यसाः यज्ञो यत्र पराक्रान्तस्कम्भन्तम् ब्रूहिगतमस्मि देवतः ये पुरुषे ब्रह्म विदुस्ते वेदुः परमेष्ठिनम् यो वेद परमेष्ठिनम् यश्च वेद प्रजापतिम् ज्येष्ठम् ये ब्राह्मणम् विदुस्ते स्कम्भमानुसंवेदुः यस्य शिरो वैश्वानश्चक्षुरङ्गीरसो भवन् अङ्गानि यस्य जातमस्कम्भन्तम् ब्रूहिगतमस्मि देवतः यस्य ब्रह्ममुखमाहुर्जिह्वाम् मधुकशामुता विराजमूहो यस्याहुस्कम्भन्तम् ब्रूहिगतमस्मि देवतः यस्मादृजोः अपातक्षम् यजुर्यस्मादपाकषम् सामानि यस्य लोमान्यसर्वाङ्गिरसो मुखम् स्कम्भन्तम् ब्रूहिगतमस्मि देवतः अतच्छाखाम् प्रतिष्ठन्तीम् परममेव जनाः विदुः उतो सम्मन्यते शाखामुपासते यत्रादित्याश्च रुद्राश्च वसवश्च समाहिताः भूतम् च यत्र भव्यम् च सर्वे लोकाः प्रतिष्ठिताः स्कम्भन्तम् ब्रूहिगतमस्मि देवतः यस्य त्रयस्त्रिंशद्देवानिधिम् रक्षन्ति सर्वदा निधिन्द्रमज्ञको वेदयम् देवाभिरक्षथ यत्र देवा ब्रह्मविदो ब्रह्मज्येष्ठमुपासते
यो वेदान् विद्यात् प्रत्यक्षम् स ब्रह्मा वेदीता स्यात् बृहन्धो नाम ते देवालये सतः परिजज्ञिरे एकम् तदङ्गम् स्कम्भस्यासदाः पावजनाः यत्र स्कम्भप्रजनयन् पुराणम् व्यवर्तयते एकम् तदङ्गम् स्कम्भस्य पुराणमनुसंवेदुः यस्य त्रयस्त्रिंशद्देवाङ्गे गात्राः विभेदिरे तान् वै त्रयस्त्रिंशद्देवानेके ब्रह्मविदो विदुः हिरण्यगर्भम् परममानत्युज्यम् जनाः विदुः स्कम्भस्तदग्रे प्रासिञ्चद्धिरण्यम् लोके अन्तरा स्कम्भे लोकाः स्कम्भे तपस्कम्भे ध्यतमाहीतम् स्कम्भत्वावेद प्रत्यक्षमिन्द्रे सर्वम् समाहीतम् इन्द्रे लोकादिन्द्रे तप इन्द्रे ध्यतमाहीतम् इन्द्रम् त्वावेद प्रत्यक्षम् स्कम्भे सर्वम् प्रतिष्ठितम् नामनाम् नायोहनेति पुरादोर्यात् पुरोषदाः यदजः प्रथमम् सम्बभूवः तत्पराज्यविजयस्मान्नान्यत्परमस्ति भूतम् यस्य भूमिप्रमान्तरिक्षमुतोदरम् दिवम् यश्चक्रे मूर्धानम् तस्मै ज्येष्ठाय ब्रह्मणे नमः यस्य सूर्यश्चक्षुश्चन्द्रमाश्च पुनर्नवः अग्नेयश्चक्रास्याम् तस्मै ज्येष्ठाय ब्रह्मणे नमः यस्य रातः प्राणापानो चक्षुरङ्गीरसो भवन् दिशो यश्चक्रे प्रज्ञानेस्तस्मै ज्येष्ठाय ब्रह्मणे नमः स्कम्भोदाधारद्या वा पृथिवी वेदिमे स्कम्भोदाधारोर्वा आन्तरिक्षम् स्कम्भोदाधारप्रदिशः सर्वे स्कम्भजिदम् विश्वम्भव नमाविवेश यश्रवात्तपरसो जातो लोकान् सर्वान् समानशे सोमै यश्चक्रे केवलम् तस्मै ज्येष्ठाय ब्रह्मणे नमः कथम् मातो नेलयति कथम् न रमते मनः किमापः सत्यम् प्रेप्सम् तेर्नेलयन्ति कदाचन महद्यक्षम् भुवनस्य मध्ये तपधिक्रान्तम् सलिलस्य पृष्ठे तस्मिन् क्षयन्ते युगे च देवावृक्षस्य स्कन्धः परितरिवसाः यस्मै हस्ताभ्याम् पादाभ्याम् वाचा श्रोत्रे चक्षुषा यस्मै देवाः सदा बलिम् प्रयच्छन्ति विविधेकम् स्तम्भम् ब्रूहितमस्मि देवतः अपरतस्य हतन्तमो व्यावृत्तस्य पाप्मनाः सर्वाणि तस्मिन् ज्योतिम् धिजारित्रीणि प्रजापतौ यो वेतसम् हिरण्यकम् तिष्ठन्तम् सलिले वेद स वै गुह्यः प्रजापतिः तन्त्रमेके युवजीविरूपे अभ्याक्रामम् वयतश्चन्नयूषम् काम्यातन्तोः स्थिरते धत्ते अन्यानापवृञ्जाते नगमातो अन्तम् तयोरहम् परविलित्यन्तोरिभरविजानामि यतरा परस्तात् पुमाहानेन द्वयत्युद्रेणत्ति पुमाहानेन द्विजभाराधिनाके इमे मयोगा उपतस्तभुर्विवम् सामाहारि चक्रुस्तसराणि पादवे